इसका भाग एक पहले वीडियो में आ चुका है तो भाग दो में हम संकल्प को पूरा करेंगे तिथि पार नक्षत्र योग जो है पंचांग के उपाकर्म भाग में दिया होगा वहां से कर सकते हैं ओम विष्णु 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 ओम अदिया श्री ब्राह्मणो नि द्वितीया श्री श्वेता वाराहकल्पे वै वस्वतमनवन्तरे अष्टाविंशतितमे कलियुगे कलिःप्रथमाचरणे बौद्धावतारे भूर्लोके जम्बूद्वीपे भरतखण्डे भारतवर्षे हिमाचलप्रदेशे कुल्लू प्रान्ते या जनपदे आने उपमण्डल अन्तर्गते समेषानां निःग्रामे कालायुक्तानां संवत्सरे पौषमासे शुकले पक्षे चतुर्दशयां शुभा परबने पुण्यां रविवासरे भारत द्वाज गोत्रह राज कुमार शर्मणः प्रातः बेलायं सर्वकारमसु शुद्धियारतम् शोतस्मर्ते पुराणक्ता फलाप्राप्तियारतम् श्रीगायत्रे भगवत्यै प्रीत्यरथं च सन्ध्याकरमहङ्करिषये श्रुतस्मृते प्राणुक्ता श्रुतस्मृते प्राणुक्ता फलप्राप्त्यरथं श्रीभगवती गायत्री देव्यै प्रीत्यरथं च संध्या उपासना करमं च अहं करेश अब इस मंत्र से विनियोग आम आरितं चेते माध छन्द सो खमर्षण ऋषिरानुष्टप् छन्द भावावृत्तं दैवतामपामुपसपर्शने विनियोगः अं ऋतं चेति माधुच्छन्दसो घमर्षण छन्दो भावावृत्तं दैव

अमृत चत भीता तपस्थ्य जाहत तत रात्रहत समुद्रो अर्णव समुद्रादर्णवा दि संवत्सर अजात अहोरात्राण विधध बिशावस्या मिश्रतो वशी सूर्या चंद्रमा सूत यथा पूर्वा माकल्पायत दीवं चा पृथिविं चंतारिक्षामतो स्वाहा अम रीतं चा सत्यं चा भीत धातपसोऽध्यजाह्यता ततो रात्र्यजायत ततः समुद्र अर्णवः समुद्रान्धर्णवान्तधि संवत्सरो अजाह्यत अहोरात्राणि विदध विदध विश्वसया विधत् विधत् विषवसया विधत् विषवसया मिषत वशी सूर्या चन्द्रमसौ धाता यथा पूर्वा मकल्पयत् मकल्पयत् दिवं च पृथिवीम् अंतरिक्ष मथो स्वाहा